मुकुन्दमाला स्तोत्रम्। ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा। जयतु जयतु देवो देवकी नन्दनोऽयम् जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः। जयतु जयतु मेघश्यामलः कोमलाङ्गः जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलतानन्दनेनापिरन्तुम् भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम्। एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे दिशतु मानसराजहंसः। प्राणप्रयाण समये कफवात पित्तैः कण्ठावरोधन विधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततम् मन्द मन्द हसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। करचरण सरोजे कान्तिमन्नेत्रमीने श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जो जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि। सरसि जनयने सशङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिप्पवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः। भवजलधि गतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषम विषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां। भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मकाः कातरत्वं। सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम्। तृष्णातो ये मदनपवनो धूतमोहोर्मिमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराखे महति जलधौ मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ। मात्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यान जातं। मास्मार्षं माधव त्वामपि भुवनपते चेतसा पन्हुबाणान् मा भुवं त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणित्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्द पादतुलसीं मूर्धन्यमाधोक्षजम्। ये लोकाः शृणुत प्रसूति मरणव्याधिश्चिकित्सामिमां योगज्ञाः समुदहरन्ति मुनयो यां याज्ञवल्क्यादयः। अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयतां तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम्।
हे मर्त्याः परमं हितं शृणुत वो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रम् सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुपयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विनायक्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हानः पूर्वम् वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथा नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराकावयम् मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्र पराक्रमं मुरारे तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्रतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवगीते माता मित्रं बलरिपुसुतस्त्वय्यतोऽन्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम्
तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वम् संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलम् स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेवा श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्णा गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागर तरंग शीकरा सार तारकित चारुमूर्तये भोगि भोगशयनीय शायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवर पद्मशरावभूताम् तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण मुकुन्दमाला स्तोत्रम् ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा जयतु देवो देवकी नन्दनोऽयम् जयतु कृष्णो वृष्णिवंश प्रदीपः जयतु मेघश्यामलः कोमलाङ्गः जयतु पृथ्वी भारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम् भावे हृदय भवने भावयेयं भवन्तम् नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्ण त्वदीय पद पंकज पञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाण समये कफवात पित्तैः कण्ठावरोधन विधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्द हसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् करचरण सरोजे कान्तिमन्नेत्रमीने श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जोर्जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने स शङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिप्पवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः
भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मकाः कातरत्वं सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनो धूतमोहोर्निमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ मात्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यान जातम् मास्मार्षं माधव त्वामपि भुवनपते चेतसा पन्हुवानान् मा भुवं त्वत्सपर्याव्यतिकरनहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणित्वन्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्द पादतुलसीं मूर्धन्यमाधोक्षजम् ये लोकाः शृणुत प्रसूतिमरणव्याधिश्चिकित्सामिमां योगज्ञाः समुदहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रम् सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुपयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्य सम्पूज्य मन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजग सन्दष्ट सन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानं विनायकपदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः
श्रीमन्नाम प्रोच्य नारायणाख्यं केन प्रापुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वा प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथा नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदं सेवायै मृगयामहे नरमहो मूकावराका वयम् मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारे तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्रतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवगीते माता मित्रं बलरिपुसुतस्त्वय्यतो न्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेवा श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनन्त वैकुण्ठ मुकुन्द कृष्णा गोविन्द दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागर तरंग शीकरा सार तारकित चारुमूर्तये भोगि भोग शयनीय शायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवर पद्मशरावभूताम् तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण मुकुन्दमाला स्तोत्रम् ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा जयतु देवो देवकी नन्दनोऽयम् जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु मेघश्यामलः कोमलाङ्गः जयतु पृथ्वीभारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलतानन्दनेनापि रन्तुम् भावे हृदय भवने भावयेयं भवन्तम्
नास्थाधर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीय पद पङ्कज पञ्जरान्तम् अद्यैव मे दिशतु मानसराजहंसः प्राणप्रयाण समये कफवात पित्तैः कण्ठावरोधन विधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्द मन्द हसिताननाम्बुजम् नन्दगोपतनयं परात्परम् नारदादिमुनिवृन्दवन्दितम् करचरण सरोजे कान्तिमन्नेत्रमीले श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जोर्जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने स शङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिप्पवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः भवजलधि गतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषम विषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मकाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनो धूतमोहोर्मिमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ मात्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यान जातं मा स्मार्षं माधव त्वामपि भुवनपते चेतसापन्मुवानान् मा भुवं त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणित्वन्व समर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्द पादतुलसीं मूर्धन्यमाधोक्षजम् ये लोकाः शृणुत प्रसूति मरणव्याधिश्चिकित्सामिमाम् योगज्ञाः समुदहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रम् सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुपयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रारुद्रपितामह प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोर्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्
हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचत्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्य सम्पूज्य मन्त्रं संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रं सर्वैश्वर्यैकमन्त्रं व्यसनभुजग सन्दष्ट सन्त्राणमन्त्रं जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हानः पूर्वम् वा प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथा नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपय ग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराकावयम् मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्र पराक्रमं मुरारे तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं शतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवगीते माता मित्रं बलरिपुसुतस्त्वय्यतो न्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्णा गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम्
क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगि भोगशयनीयशायिने माधवाय मधुविद्विषे नमः। यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण। मुकुन्दमाला स्तोत्रम्। ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा। जयतु जयतु देवो देवकी नन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गः जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलता नन्दनेनापिरन्तुम् भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम्। एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाण समये कफवात पित्तैः कण्ठावरोधन विधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततम् मन्द मन्दहसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। करचरण सरोजे कान्तिमन्नेत्रमीने श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जो जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि। सरसि जनयने सशङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिप्पवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः। भवजलधि गतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषम विषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां। भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मकाः कातरत्वं। सरसिजतृषि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम्। तृष्णातो ये मदनपवनो धूतमोहोर्मिमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराखे महति जलधौ मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ। मात्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यान जातं। मास्मार्षं माधव त्वामपि भुवनपते चेतसा पन्मुवानान् मा भुवं त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणित्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्द पादतुलसीं मूर्धन्नमाधोक्षजम्।
ये लोकाः शृणुत प्रसूतिमरणव्याधिश्चिकित्सामिमाम् योगज्ञाः समुदहरन्ति मुनयो याम् याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम् तत्पीतम् परमौषधम् वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमम् हितम् शृणुत वो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रम् सप्रणवम् प्रणामसहितम् प्रावर्तयध्वम् मुहुः पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुः स्फुलिङ्गो लघुः तेजो निःश्वसनम् मरुत्तनुतरम् रन्ध्रम् सुसूक्ष्मम् नभः क्षुद्रा रुद्रपितामहः प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यम् त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकम् सरसीरुहाक्ष सततम् सम्पद्यताम् जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परम् जानामि न त्वाम् विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विनायक्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हानः पूर्वम् वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति माम् स्मर लोकनाथा नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यम् कञ्चित् पुरुषाधमम् कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराकावयम् मदन परिहर स्थितिम् मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्र पराक्रमम् मुरारे तत्त्वम् ब्रुवाणानि परम् परस्मात् मधुक्षरन्तीव सताम् फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलम् पतत्यवश्यम् श्रतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयम् कृष्णरसायनम् पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलम् तावकी देवकी ते माता मित्रम् बलरिपुसुतस्त्वय्यतो न्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णम् नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः
कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वम् संसारसागर निमग्नमनन्त दीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलम् स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेवा श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्णा गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागर तरंग शीकरा सार तारकित चारुमूर्तये भोगि भोगशयनीय शायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवर पद्मशरावभूताम् तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण मुकुन्दमाला स्तोत्रम् ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा जयतु देवो देवकी नन्दनोऽयम् जयतु कृष्णो वृष्णिवंश प्रदीपः जयतु मेघश्यामलः कोमलाङ्गः जयतु पृथ्वी भारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम् भावे हृदय भवने भावयेयं भवन्तम् नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्ण त्वदीय पद पंकज पञ्जरान्तम् अद्यैव मे दिशतु मानसराजहंसः प्राणप्रयाण समये कफवात पित्तैः कण्ठावरोधन विधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्द हसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् करचरण सरोजे कान्तिमन्नेत्रमीले श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जोर्जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने स शङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिप्पवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः भवजलधि गतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां
विषमविषयतो ये मज्जतामप्लवानाम् भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधम् दुस्तरम् निस्तरेयम् कथमहमिति चेतो मास्मकाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनो धूतमोहोर्निमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराख्ये महति जलधौ मज्जताम् न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावम् प्रयच्छ मात्राक्षम् क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषम् श्राव्यबन्धम् तव चरितमपास्यान्यदाख्यान जातम् मास्मार्षम् माधव त्वामपि भुवनपते चेतसापन्मुवानान् मा भुवम् त्वत्सपर्याव्यतिकरनहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवम् मुररिपुम् चेतो भज श्रीधरम् पाणित्वन्द्व समर्चयाच्युतकथाः श्रोत्रद्वयत्वम् शृणु कृष्णम् लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्द पादतुलसीम् मूर्धन्न माधोक्षजम् ये लोकाः शृणुत प्रसूति मरणव्याधिश्चिकित्सामिमाम् योगज्ञाः समुदहरन्ति मुनयो याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम् तत्पीतम् परमौषधम् वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमम् हितम् शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रम् सप्रणवम् प्रणामसहितम् प्रावर्तयध्वम् मुहुः पृथ्वीरेणुरणुपयांसि कणिकाः फल्गुः सुलिङ्गो लघुः तेजो निःश्वसनम् मरुत्तनुतरम् रन्ध्रम् सुसूक्ष्मम् नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यम् त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकम् सरसीरुहाक्ष सततम् सम्पद्यताम् जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परम् जानामि न त्वाम् विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्य सम्पूज्य मन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजग सन्दष्ट सन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्म साफल्यमन्त्रम् व्यामोह प्रशमौषधम् मुनिमनोवृत्ति प्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विनायकपदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हानः पूर्वम् वा प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति माम् स्मर लोकनाथा
नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराका वयम् मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारे तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं शतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवगीते माता मित्रं बलरिपुसुतस्त्वय्यतो न्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेवा श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्णा गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागर तरंग शीकरा सारतारकित चारुमूर्तये भोगि भोगशयनीय शायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवर पद्मशरावभूताम् तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण मुकुन्दमाला स्तोत्रम् ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दा जयतु देवो देवकी नन्दनोऽयम् जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु मेघश्यामलः कोमलाङ्गः जयतु पृथ्वीभारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयो द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलतानन्दनेनापि रन्तुम् भावे हृदय भवने भावयेयं भवन्तम् नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तक प्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि
कृष्ण त्वदीयपदपङ्कज पञ्जरान्तम् अद्यैव मे दिशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततम् मन्दमन्दहसिताननाम्बुजम् नन्दगोपतनयम् परात्परम् नारदादिमुनिवृन्दवन्दितम् करचरणसरोजे कान्तिमन्नेत्रमीले श्रममुषि भुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीयतेजो जलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने सशङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुम् सुखतरमपरम् न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरम् यातनाः नामीनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः आलस्यम् व्यपनीय भक्तिसुलभम् ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दास्यस्य किम् न क्षमः भवजलधि गतानाम् द्वन्द्ववाताहतानाम् सुतदुहितृकलत्रत्राणभारार्दितानाम् विषमविषयतो ये मज्जतामप्लवानाम् भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधम् दुस्तरम् निस्तरेयम् कथमहमिति चेतो मास्मकाः कातरत्वम् सरसिजतृषि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनो धूतमोहोर्मिमाले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराख्ये महति जलधौ मज्जताम् न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावम् प्रयच्छ मात्राक्षम् क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषम् श्राव्यबन्धम् तव चरितमपास्यान्यदाख्यान जातम् मा स्मार्षम् माधव त्वामपि भुवनपते चेतसापन्मुवानान् मा भुवम् त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवम् मुररिपुम् चेतो भज श्रीधरम् पाणित्वन्व समर्चयाच्युतकथाः श्रोत्रद्वयत्वम् शृणु कृष्णम् लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्द पादतुलसीम् मूर्धन्नमाधोक्षजम् ये लोकाः शृणुत प्रसूति मरणव्याधिश्चिकित्सामिमाम् योगज्ञाः समुदहरन्ति मुनयो याम् याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम् तत्पीतम् परमौषधम् वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमम् हितम् शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रम् सप्रणवम् प्रणामसहितम् प्रावर्तयध्वम् मुहुः पृथ्वीरेणुरणुपयांसि कणिकाः फल्गुः स्फुलिङ्गो लघुः तेजो निःश्वसनम् मरुत्तनुतरम् रन्ध्रम् सुसूक्ष्मम् नभः क्षुद्रारुद्रपितामह प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यम् त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकम् सरसीरुहाक्ष सततम् सम्पद्यताम् जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरु हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परम् जानामि न त्वाम् विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचत्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः
शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्म साफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् वेदश्चेदफलानि पूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हानः पूर्वम् वा प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथा नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराकावयम् मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्र पराक्रमं मुरारे तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्रतसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिबा दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवगीते माता मित्रं बलरिपुसुतस्त्वय्यतोऽन्यन्न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलम् स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्णा गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न भक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागर तरंग शीकरासार तारकित चारुमूर्तये भोगि भोग शयनीय शायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवर पद्मशरावभूताम् तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण